शांतये ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम ओम आपो ज्योतिरसामृतं ब्रह्म पूर्ववस्तु दक्षिण दिग्भागे श्रीशैलस्य भरद्वाज तीर्थे अस्मिन् वर्तमानेनां व्यवहारिक चान्द्रमानेनां प्रभवादि षष्ठीपतितौ वासरः सौम्यवासरयुक्तायां कलशंगंध पुष्पाक्षतैरभ्यर्च्य कलशमुपरि हस्तनिधाय कलशस्य मुखे विष्णुः कंठे रुद्रसमासदः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृता उक्षौ सागराः सर्वे सप्तद्वीपा वसुन्धरा निर्वेदः सामवेदोऽर्थधर्वणः अंगे नवामृतमावः सम्राडापो विराडापः स्वराडापः छन्दांगुष्यापो जीगुष्यापो यजोगुष्यापः सत्यमापः सर्व देवताः भूर्भुवस्वरा भवो गंगे जमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु भूर्भुवस्वो भूर्भुवस्वो भूर्भुवस्वा असने देपनरश्मासु चक्षुपण प्राणमिगनो देहि भोगो सूर्यमुच्चरन्तमनमते मनया यथास्थानमुपक्वयते अस्मिन् हरिद्रामम्बे सुमुखं श्री महागणपतिं ध्यायामि आवाहयामि ओम गणानां त्वा गणपतिगुं वामहे कविं कवीना उपमस्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः ओम श्री महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि अवरद्गजद स्वर्ण सिंहासनो समर्पयामि पादयोः पाद्यं समर्पयामि स्मारङ्गमामभो यस्य क्षयाय जन्मधा आपो जनयथा जनः महागणाधिपतये नमः शुद्धोदकस्थानं समर्पयामि महागणपतये नमः वस्त्रार्थं वक्षदां समर्पयामि पवित्रं परमं पवित्रं प्रजापतेर्यत् सहजं परस्तात् आयुष्यमग्निं व्रजमुञ्च शुभ्रं यज्ञोपवेदं बलमस्तु तेजा महागणाधिपतये नमः यज्ञोपवीतार्थं पुष्पाणि समर्पयामि गन्धद्वारान्दुरादर्शा नित्यपुष्टाङ्गरीषिणी ईश्वरेगं सर्वभूतानां त्वामिहोपह्वये महागणपतये नमः दिव्यारोहन्त पुष्पिणी हृदाश्च पुण्डरीकानि समुद्रस्य गृहाय मे अलङ्करणार्थं वक्षदाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम कालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय ओम नमः श्री महागणाधिपतये नमः पुंसीज्जातवेदो कामस्सौ पुरुषं जगतो आगहि श्रिया मा परिपातय अध्यक्षणे पुन्दर्शयामि धूपदीपानन्तरे शुद्धाचमने समर्पयामि ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि राजनानन्तराचमने समर्पयामि रक्षां धारयामि हर नमः पार्वतीसुतये हर हर गणाधिपा ओम सुसंग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते महागणाधिपतये नमः सुवर्ण दिव्य मंत्र पुष्पान् समर्पयामि समस्त राजोपचार भक्तोपचार यथा सिक्तोपचार देवोपचार पूजान् समर्पयामि स्मृत्याचना अमोक्त्यादव पूजा क्रियादिजो योनं सम्पूर्णतां याति सद्यो विघ्नमस्तु वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा विघ्नं कुरु मे देव सर्वकार्येषु येषु सर्वदा महागणपतये नमः प्रार्थना नमस्कारान् समर्पयामि यज्ञेन यज्ञमयदन्त देवानि धर्माणि प्रथमान्यासन् ते हनाकं महिर्भे मानो वरुणेह बौद्धर्षकं समानाय प्रमोषि अस्मिन् कुम्भे सकलतीर्थाधिपतिं वरुणं ध्यायामि वरुणमावाहयामि वरुणाय नमः आसनो समर्पयामि पादयोः पाद्यौ समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्तमयामि ओम प्रदेशे नमः ओम अपाम्बतये नमः ओम स्वरूपिणे नमः ओम मकरवाहनाय नमः ओम पाशहस्ताय नमः ओम दंडधराय नमः ओम जलाधिपतये नमः ओम पश्चिमदिक्पतये नमः ओम सकलतीर्थाधिपतये वरुणाय नमः नानाविध परिमलपत्र पुष्पार्चन पूजां समर्पयामि धूममाग्रापयामि ओम धूर्वसदोर्वदोर्वन्दं दोर्वदं योऽस्मान् धूर्वजितं धूर्वयं धूर्मामा
ोन्वाग्रापयामि ओम बुद्धिप्यस्तजातवेदो भक्तिर्निर्जमम प्रत्यक्षदेवं दर्शयामि ध्रुवदीपानन्तरे शुद्धात्मने समर्पयामि మేడం ఓం త్రుంబకాయ విద్మహే పాదహస్తాయ ధీమహి తన్నో ప్రచోదయాత్ వరుణాయ నమః కర్పూరనీరాజనం దర్శయామి నీరాజనానంతరే శుద్ధాత్మనే సమర్పయామి హర హర మహాదేవ హర ఓం దధిక్రావిన్నోకారసం దిష్టోరస్వస్య వాదినా యత్తే పవిత్రమర్చిషే బ్రహ్మదేన పునీమహే వైశ్వదేవి పునతే దేవ్యాగాదో వైశ్వానరో రశ్మిభిర్వాపునాతో యావా పృథివీ పయసా పయోపి అగ్నే దక్షై పునాహిమా ఏనాపో దివ్యం కసః సుదుఘాహి పయస్వదే బ్రాహ్మణే సమృతగో హితో సుదుఘాహి కృతస్తుతః పావమాన్య పునందుమా పవిత్రం శతో ఓం ప్రాచ్యాదిదేవార్తుజో మాతయిందా దక్షిణాయ దివాసా విదురో మాతయిందా ప్రతీయాజో మాతయిందా దీచాం విద్యాభవోర్జయో వనస్పతయో మాతయిందా ఊర్ధ్వాయాం సంవత్సరో యజ్ఞపతిర్మాతయిందా సముద్రం వప్రిహిమా మిస్సాములో నిమగచ్చదా అక్షత్ర ప్రతియా భూయా సంభావ सहनौ भुनक्तं यो वेदनिहितं गुहायां परमे व्योमन्यो पृथिवीर्या ओषधयः ओषधीभ्योऽन्नो पुरुषः सवायेष पुरुषोन्नरसमयः अयं दक्षिणपक्षः श्लोको भवति यास्ताश्च पृथिवीश्रिताः अधैरपि यन्त्यन्ततः ब्रह्मोपासते तस्मात् सर्वौषधं पुरुषविदः यानो दक्षिणः पक्षः आत्मा बुद्धं प्रतिष्ठा शरप्येष श्लोको भवति मनुष्यास्पदवच्चये प्राणो हि प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः सर्वदिशमुच्यते प्राणमयात्
तदप्येश्लोको भवति वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचन अन्योऽन्तर आत्मा विज्ञानमयः येनैष पूर्णः समायेन वशिरः दक्षिणः पक्षः यमुत्तरः पक्षः आत्मपुच्छं प्रतिष्ठानः तदप्येश्लोको भवति विज्ञाने यज्ञं तनुते कर्माणि तनुते स्थमुपासते ज्ञानं ब्रह्मवेद्वेदा तस्माच्चेन्न प्रमाद्यति पूर्वस्य सर्वान् कामान् समश्नुते पूर्वस्य मात्वा एतस्मात् विज्ञानमयात् आनन्दमयः येनैष पूर्णः समायेष पुरुषविध एवं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः ब्रह्मपुच्छं प्रतिष्ठा येनैष पूर्णः समायेष पुरुषविध एवं ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति नैव स भवति पुनः विद्वानमुल्लोकं प्रेत्य च न गच्छति अमुल्लोकं प्रेत्य चित्समश्नुता स्वकामयता बहुस्यां प्रजाये येति सतपोतप्यता ऋते येनात्मे निरुक्ते लयने भयं प्रतिष्ठां विन्दते मनसो भयं ततो भवति एवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति एव भयं विदिशो मन्वानस्य तदप्येष श्लोको भवति इति सूर्यः मृत्युर्धावति पञ्चम इति अस्येयं पृथिवी सर्वदा वित्तस्य हे ये शतं मानुषा आनन्दाः श्रोत्रियस्य नागामहदस्य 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 स य एवंवितो लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामते एतं विज्ञानमनमात्मानमुपसङ्क्रामते मनोमयमात्मानमुपसङ्क्रामते एतमानमुपसङ्क्रामते स यश्चायं पुरुषे स एकः अस्मात् भवति यतो वाचो निपटानन्दं ब्रह्मणो विद्वान् पुनस्थिति तपते उपेक्षे वाशयेते आत्मानग्स्पृणिते एवं वेद इत्युपनिषदु इन्द्रो बृहस्पतिः सिंहा विष्णुरुक्रमः ब्रह्मणे नमस्ते वायु रूपं चौरुत्तररूपं आकाशसन्धिः वायुसन्धानौ यधिलोकम् अथादिज्योतिषौ पूर्वरूपम् आदित्य उत्तररूपं सन्धिः वैद्युतसन्धानौ यधिज्योतिषम् अथादिविद्यौ आचार्यसन्धिः प्रवचनगो सन्धानौ यधिविद्यम् अथाधिप्रजौ पूर्वरूपम् हितोत्तररूपं धानौ यधिप्रजम् अथाध्यात्मौ आहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपौ सन्धिः जिह्वा सन्धा
सन्धीयते प्रजया पशुभिः यश्चन्दसा वृषभो विश्वरूपः समेन्द्रो मेधया स्पृणोतु शरीरं मे विदर्शनो कर्णाभ्यां श्रुतं मे गोपाया निर्वाणाचीनमात्मनः ओमशां पशुभिः सह स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा यशो दिनेशाधि स्वाहा भूरिति वाह्यं लोकः सुवरित्यसौ लोकः आदित्येन वाव सर्वे लोका महीयन्ते इति वायुः भूरिति वा अग्निः महयिति ब्रह्मा भूरिति वै प्राणः सुवरिति व्यानः अन्येन वाव सर्वे चतस्रश्चतस्रो व्याहृतया ब्रह्मा स येषोऽन्तर्हृदय आकाशात् येषस्तन इवावलम्बते तिष्ठते सुवरित्या स्वामिति शस्त्राणि सगुंशन्ते ओमिति ब्रह्मा प्रसौते ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रभक्षन्नाहञ्ज स्वाध्याय प्रवचने च श्रमश्च स्वाध्याय अतिथयश्च स्वाध्याय प्रवचने च मानुषञ्च आचार्याय प्रियं धनमाहृत्य प्रजातन्तो मां व्यवच्छेत्से धर्मान्न येषां त्वयासनेन प्रश्वसितव्यौ अश्रद्धया ध्येयौ नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः तवतयानो रुद्रमृडया मया गिरिशन्त भिजाकसे गुंसे पुरुषं जगतो जगदयक्ष्मगो सुमन असतो अहेगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः प्रतिनो विसंयो वायुधायानातताय धृष्टवे शम्भवे नमः अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय वन्दयते भक्तीनां व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने तेनानां पतये नमो नमो निषङ्गिन
विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चदेवानां पतये नमो नमः सृगाविभ्यो धिगागुं सद्यो मुष्टतां पतये नमो नमो शिवभ्यो नक्तञ्चरत् प्रगृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय नम आतन्वारेभ्यः प्रतिदधायच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यस्वभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो भावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो बृहते च वर्षीयसेत नमो वृद्धाय च समृद्धने च चतुर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च दात्याय च नमः शिष्ट्याय चार्याय च नमैर्हिन्याय च प्रपथ्याय च नमः किगोशिलाय च क्षजनाय च नमः कभर्दिने च पुनस्तये च नमो गोष्ठ्याय च याय च नमस्तर्याय च गेक्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागोसव्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमो भक्तिभ्यो देवानां हृदयेभ्यो नमो श्रीनकेभ्यो नमो विचिन्वक्येभ्यो नमः आनिर्हते रुद्रस्य भेषजीतयानो मृडदेवसे हिमागो रुद्राय तपसे कभर्दिने क्षयद्वी नमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् क्षयद्वीराय नमसा विधेमते छन्दयोस्य मनुरायते अस्मन्निव पङ्कसेना हरिणो रुद्रस्य हेतुर्वृणध्वपरे क्लेशस्य दुर्भ्यस्तनश्वमीभ्यस्तोकाय वृक्ष आयुधं निधाय कृत्यं वसानस्ते सहस्रयो हेतयोन्य अस्मन्निव पङ्कता सहस्राणि सहस्रदा बाहुवोस्तव हेतया श्यामीशानो भगवः पराचीना मुखाकृधि सहस्रशो ये रुद्राधिभूम्या भागो सहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवादि नीलग्रीवासि दिगन्धादिवगो रुद्रावुपस्थिता ये भूतानामधिपतयो विशिखासक्कभर्तिना अन्येषु विविध्यन्ति पात्रेषु पिबतो शयैलभृतायं युतः तीर्थानि प्रचरन्ति सुकावन्तो निषङ्गिणः ययेतावन्तस्य भूयागुंसश्च दिशो रुद्र वितस्थिरे दश प्रदेशेर्दशो देशेर्दशोर्ध्वास्तेभ्यो तेनामृळयं विवेयं भीष्मायश्च रुद्रो विश्वा भुवनादिवेश तस्मै रुद्राय नमोऽस्तु नमोऽस्ति यस्पृशो सुधन्वायो विश्वस्य क्षयति वेदस्य महेशौ मायया सर्वानवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः येनान्येनाय विष्णवे मृत्युर्मे पाहि सच मे यक्ष्मं च मे नाम यच्च मे मित्रं च मे भयं च मे सुगं च मे शोषा च मे सुगिरं च मे नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचि शान्तिः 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 चोदिताया चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषे परादां वैश्वदेवीं वाचमुद्याभ्यः शर्म भेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगतो शर्म ब्रह्म प्रजापतिः भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये